इतः परं चित्राधिकरणम् अत्र वाक्यभेदभयात् नामधेयत्वं चित्रादि शब्दानाम् उच्यते। उद्भिद शब्दस्तु न कुत्रचित् रूढः यौगिकः उभयत्र संभवद्वृत्तिकः चित्रादि शब्दस्तु गुणे रूढः तत्र विचारः क्रियते। चित्रया यजेत पशुकामः पंचदशानि आज्यानि सप्तदशानि पृष्ठानि त्रिवृत् बहिष्पवमानम् इति शब्दाः अत्र उदाह्रियन्ते। चित्रया यजेत पशुकामः इति वाक्यमस्ति। तत्र चित्रा यागेन पशुफलं भावेदित्यर्थः। पंचदशानि आज्यानि आज्यं नाम स्तोत्र विशेषः। तत्र पंचदश संख्याकानि स्तोत्राणि भवन्ति। आज्यस्तोत्राणि सप्तदशानि पृष्ठानि इति वाक्यम्। पृष्ठस्तोत्राणि अपि भवन्ति। तत्र षट् पृष्ठानि प्रसिद्धानि। तत्र पृष्ठस्तोत्रेषु सप्तदशत्व संख्या उच्यते। पंचदशत्वं सप्तदशत्वं च कथमिति अनन्तरं वदामि। अनन्तरं त्रिवृत् बहिष्पवमानम् इति वाक्यं वर्तते। तत्र त्रिवृत् शब्दः अपि नामधेयम्। अत्र पूर्वपक्षी वदति चित्रया इत्यत्र चित्रशब्दः चित्रत्ववाची। स्त्री प्रत्ययः ताप् इति सः प्रत्ययः स्त्रीत्वं बोधयति। चित्रया इत्यत्र चित्रत्वं स्त्रीत्वं च विधीयते। तयोः एकपदोपात्तयोः साहित्यमपि अवगम्यते एकपदोपात्तत्वादेव। अपि च चित्रत्वं स्त्रीत्वं च प्राणिषु एव भवति। तथा च प्राणिद्रव्यक यागस्य उद्देश्यत्वं लभ्यते। चित्रत्व स्त्रीत्वयोः किम् उद्देश्यम् इति पृष्टे प्राणिद्रव्यकत्वं प्राणिद्रव्यक यागः उद्देश्यः इति स्वीक्रियते। परन्तु प्रकृतो यागः दधि मधु घृतं पयोधानाः उदकं तण्डुलाः तत्संसृष्टं प्राजापत्यम् इति। तत्र प्राणिद्रव्यकत्वं नास्ति इति कृत्वा तस्य उद्देश्यत्वं वक्तुं न शक्यते। अतः
सर्व पशुयागानां प्रकृतिभूतः यः अग्निशोमीय यागः तदुद्देशेन अथवा सर्व पशुयागोद्देशेन चित्रत्वं स्त्रीत्वं च विधीयते। अत्र किञ्चित् वक्तव्यम्। चित्रया यजेत पशुकामः इति वाक्यम् यत्र अस्ति तत्र दधि मधु घृतं पयोधाना उदकं तण्डुलाः तत्संसृष्टं प्राजापत्यमिति वाक्यम् अस्ति इति कृत्वा चित्रायागः एकः अनेक द्रव्यकः प्रजापति देवताकः इति केचित् वदन्ति। प्राचीनाः न्यायसुधाकाराः भट्टसोमेश्वराः, परन्तु खण्डदेवाचार्यः अत्र बहून् यागान् मन्यते। अतएव एतद्वाक्यविहितानां यागानाम् इति बहुवचनं तत्र प्रयुक्तं वर्तते। तैत्तिरीये तावत् एवं वर्तते, दधि मधु घृतम् आपो धानाः दधि मधु घृतम् आपो धाना भवन्ति इत्यस्ति। तत्र त्वष्टापि देवता उक्तः, देवताद्वयम् उक्तम्। तत्र अग्निः देवता भवति, त्वष्टापि देवता भवति। पुरोडाशः चरुश्च द्रव्यम् भवति। तैः किम् अतः तैत्तिरीय अनुसारेण द्विदेवत्याः बहुद्रव्यकाः एते बहवः यागाः इति सिद्ध्यति। अस्तु, अयम् एकः विषयः वक्तव्यः। ग्रन्थकारेण सर्वप्रकृतिभूत अग्निशोमीय यागोद्देशेन सर्वपशुयागोद्देशेन वा चित्राद्रव्यं विधीयते, स्त्रीत्वविशिष्ट चित्राद्रव्यं विधीयते। नाम पूर्वपक्षी एवं मन्यते, स्त्रीत्वविशिष्टं चित्रत्वं प्राणिद्रव्ये एव भवति। प्राणिद्रव्ये एव भवत् इदं सर्व पशुयागानां प्रकृतिभूत अग्निशोमीयोद्देशेन विधीयते वा सर्व पशुयागोद्देशेन विधीयते वा इति चेत् तत्र प्राचीनाः वदन्ति पूर्वपक्षे अग्निशोमीय पशुयागमात्रे निवेशः। तर्हि विकृतिषु कथम् आगच्छति इति चेत् प्रकृतौ निवेशे क्रियमाणे प्रकृतिवत् विकृतिः कर्तव्या इति अतिदेशेन विकृतौ आगच्छति इति प्राचीनाः। नवीनास्तु एवं वदन्ति, सर्वपशुयागोद्देशेन विधानं चित्रत्वस्त्रीत्वयोः इति। तेषामयम् आशयः
आश्रावयेति चतुरक्षरम् अस्तु श्रौषडिति चतुरक्षरम् यजेति द्व्यक्षरम् ये यजामह इति पञ्चाक्षरम् जक्षरो वषट्कारः इत्यस्ति। एष वै सप्तदशः प्रजापतिः इति। तत्र एतेषाम् 17 अक्षराणाम् प्रजापतिः इति नाम। एतेषाम् प्रजापतिसंज्ञकानाम् अक्षराणाम् 17 विधिरपि उक्तः वेदे। एष वै 17 प्रजापतिर्यज्ञमन्वायत्तः इति। साक्षात् यज्ञमात्रोद्देशेन प्रजापतिसंज्ञकाः एते विहिताः सन्ति। तदानीं विधानं भवति चेत् प्रकृतिवद् विकृतिः कर्तव्या इति न्यायः नागच्छति। सर्वं यज्ञम् उद्दिश्य यज्ञं सर्वम् उद्दिश्य 17 अक्षराणि विहितानि। प्रकृतावेव निवेशः नास्ति, यज्ञमात्रेण निवेशः। अतिदेशात् पूर्वम् उपदेशः यदि भवति तदानीम् अतिदेशः न कल्प्यते। पश्यन्तु, 10 छात्राः सन्ति, तेषां कृते विषयं वयं वदामः। तदानीं 10 छात्राणां पुनः वचनस्य अपेक्षा नास्ति। यदि एकस्य सविधे उच्यते चेत् तेन अन्येषां सविधे वक्तव्यं चेत् विलम्बः भवति। तद्वत् प्रकृतेऽपि साक्षात् सर्वयज्ञान् उद्दिश्य चित्रत्वस्त्रीत्वयोर्विधानम्। तर्हि यस्य पर्णमयी जुहुर्भवति न पापं श्लोकगं शृणोति इत्यत्र पर्णता तावत् प्रकृतावेव विधीयते। जुहूद्देशेन पर्णता विधीयते। जुहूद्देशेन पर्णता विधीयते। तत्र अधिदेशः अपेक्ष्यते। यागे विकृति यागे प्रकृतिवद् विकृतिः कर्तव्या इति अधिदेशेन अंगानि प्राप्नुवन्ति। तत्पृष्ठभावेन जुहुः प्राप्नोति। तस्यां जुह्वां पर्णतापि प्राप्नोति। ज्ञायते वा? तर्हि यदि भवान् तत्र पर्णतां प्रकृति विकृति साधारण्येन सर्वत्र जुह्वां विदधाति तर्हि किमायाति? प्राप्तिकाल वैषम्यं भवति। एकः विधिः जुह्वां पर्णतां जुह्वां प्राप्नोति, परन्तु विलम्बेन प्राप्नोति। प्रकृतौ तु झटिति प्राप्नोति, विकृतौ तावत् जुहुः यावत्पर्यन्तम् आगच्छति तावत्पर्यन्तं प्रतीक्ष्य प्राप्नोति पर्णताम्। इदमेव प्राप्तिकाल वैषम्यम् इत्युच्यते। इदमेव प्राप्तिकाल वैषम्यम् इत्युच्यते। ज्ञातं वा? प्राप्तिकाल वैषम्यम् इति इदमेव उच्यते। अतः तत्र किम् उच्यते? प्रकृतौ एव इदम् अन्वयति। विकृतौ तावत् यदा जुहुः आगच्छति तदा जुह्वा साकं पर्णतापि आगच्छति इति वदामः। अत्र तु तथा नास्ति। साक्षात् यज्ञमात्रोद्देशेन चित्रत्वं स्त्रीत्वं च विधीयताम्। तर्हि प्राप्तिकाल वैषम्यं किमपि नास्ति।
प्राणिद्रव्यक यागमात्रोद्देशेन विधीयते इति अत्र उच्यते। इतः परं प्रश्नः, भोः एवम् उच्यते चेत् अनेक गुणविधाने वाक्यभेदः भवति किल? प्राप्ते यागे चित्रत्वं स्त्रीत्वं च विधीयते इति चेत् अनेक गुणविधाने वाक्यभेदः भवति इति। तत्र उच्यते धेनुर्दक्षिणा इतिवत् उभयविशिष्ट एककारकं विधीयते इति। धेनुर्दक्षिणा इत्यस्ति, तत्र एवं वाक्यार्थः उच्यते। दक्षिणा नाम ऋत्विक आनति साधनम्। ऋत्विक इति त्यज्यताम्। आनति साधनम् इत्यत्र आनतौ धेनुः विधीयते। आनतिम् उद्दिश्य एकधेनुः विधीयते। उभर्थः तत्र गौश्च अश्वश्च अश्वतरश्च इत्यस्ति किल, तत्र तस्य 1200 दक्षिणा इत्यस्ति। तत्स्थाने धेनुर्विधीयते। यदि एकत्वं धेनुः उभयं न विधीयते तर्हि 1200 संख्या या गोगता सा अत्र आगच्छेत्। एकत्वं धेनुश्च विधीयते इत्युक्तौ 1200 गोस्थाने एकधेनुरे विधीयते इति आयाति। तद्वत् विधीयते इति आयाति। एवञ्च एकत्व धेनुत्व उभयविशिष्ट कारकं विधीयते। प्रकृते स्त्रीत्व एकत्व विशिष्ट एककारकस्य विधानं भवति इत्युच्यते। एवम् आज्यपदेन घृतम् उच्यते। सिद्धान्ते आज्यपदस्य स्तोत्रं विशेषः अर्थः। अत्र पूर्वपक्षे आज्यपदेन घृतम् उच्यते। पृष्ठपदेन शरीर अवयवः। पृष्ठं नाम शरीरं, शरीरावयवः। स च संख्याविशिष्टः प्रकरणात् स्तोत्रांगतया विधीयते। आज्यैः स्तुवते, पृष्ठैः स्तुवते इति वाक्येन स्तोत्रं विहितम्। स्तुवते इति स्तोत्रं विहितम्। तत्र आज्यविशिष्टस्तोत्रं न विहितम्, पृष्ठविशिष्टस्तोत्रं न विहितम्। स्तुवते इत्यनेन स्तोत्रमात्रं विहितम्। तद् अस्मिन् प्रकरणे विहितमस्ति। प्रकरणात् प्रमाणात् संख्याविशिष्टः नाम 15 संख्याविशिष्टः विशिष्ट घृतं स्तोत्र विशेषे विधीयते। 17 संख्या विशिष्ट पृष्ठं प्रकरणात् स्तोत्रे विधीयते इति स्थितिः। एवमेव त्रिवृच्छब्दवाच्यं त्रिभिण्डिद्रव्यं पवनक्रिया विशिष्टं तथैव तद्वाक्येन विधीयते त्रिवृद्वैश्ववानम् इति। अत्र त्रिवृच्छब्दः सिद्धान्ते स्तोत्रीया नवकपरः। स्तोत्रीयाः याः ऋचा तासां नवत्व संख्या त्रिवृच्छब्देन उच्यते सिद्धान्ते। पूर्वपक्षे तावत् त्रिवृच्छब्दः त्रिभिण्डिद्रव्यं वदति। त्रिभिण्डी इति लता विशेषः। बहिष्पवमानं नाम पवनक्रिया विशिष्टं पवमानं पवनक्रिया विशिष्टं त्रिभिण्डिद्रव्यं बहिः विधीयते, बहिः भवति। अतः सर्वेषामपि इदम् एतेषां द्रव्याणां स्तोत्रोपकारकत्वं किम् इति चेत् अदृष्टद्वारा
स्तोत्रम यदा पठ्यते तदानीं स्तोत्र समीपे घृतं स्थापनीयं, शरीर पृष्ठं स्थापनीयम् इति पूर्वपक्षी मन्यते। उत्पत्तिवाक्येषु आज्यादिपदं गुणवाक्य प्राप्तत्वात् अनुवादः। तत्र उत्पत्तिवाक्येषु तत्र आज्यैः स्तुवते पृष्ठैः स्तुवते इत्यत्र आज्यादिपदम् अनुवादः भवति। आज्यैः स्तुवते इत्यत्र स्तोत्रमात्रं विधीयते इति पूर्वपक्षः। पूर्वपक्षी चित्राधिकरणे पूर्वपक्षी एवम् उक्तवान्, अन्ते सर्वत्र द्रव्याणां स्तोत्र समीपदेशे अधिष्ठार्थं तापनैव स्तोत्र उपकारकता इति। आज्यं नाम घृतं, पृष्ठं नाम शरीर अवयव विशेषः। 17 पृष्ठानि 17 पृष्ठानि नाम 17 शरीर अवयव विशेषाः। तत्र स्तोत्र समीपे स्थापनीयाः। तथैव 15 आज्यानि इत्यस्य 15 पात्रेषु स्थापितानि घृतानि 15 पात्रेषु स्थापितानि घृतानि अधिष्ठार्थं स्तोत्र समीपे भवन्ति। म्यूट अधिष्ठार्थं स्तोत्र समीपे भवन्ति इति स्थितिः। आज्यैः स्तुवते पृष्ठैः स्तुवते इत्यत्र आज्यपदं पृष्ठपदं च अनुवादः। 15 आज्यानि 17 पृष्ठानि इति वाक्यप्राप्तत्वात् तयोः घृत पृष्ठयोः तत्र स्तोत्रमात्रं विधीयते इति पूर्वपक्षः। सिद्धान्तः चित्रयाय चेत पशुकामः इत्यत्र चित्रा शब्दः यागनामधेयम्। प्राप्तं प्राणिद्रव्यक कर्म अनुद्य चित्रत्वस्त्रीत्वयोः उभयोः विधाने वाक्यभेदः। एकस्मिन् वाक्ये अर्थद्वयं विधीयते चेत् वाक्यभेदः कथमिति चेत् भावनायाः कर्णाकाङ्क्षायां चित्रत्वम् अन्वये चेत् तेनैव अन्वयेन कर्णाकाङ्क्षा शान्ता इति। एकत्वस्य अन्वय स्त्रीत्वस्य अन्वयः न भवेत्। एवं स्त्रीत्वस्य अन्वये सति कर्णत्वस्य अन्वयः न भवति चेत् तदर्थं पुनः भावनान्तरं वक्तव्यम् इति वाक्यभेदो दोषः। प्राप्तकर्मानुवादेन चित्रत्व स्त्रीत्व रूप अनेक गुण विधाने वाक्यभेदः भवति।
अत्र पूर्वपक्षी उक्तवान् सत्यं वाक्यभेदो भविष्यति तदर्थमेव अस्माभिः चित्रत्व स्त्रीत्व उभयविशिष्टं करणत्वं विधीयते पशुनिष्ठम् इति। तत्र वदति करणत्वमपि पशुनिष्ठं पूर्वमेव प्राप्तमिति कृत्वा विधातुं न शक्यते। उभयविशिष्टकारकविधिः न सम्भवति। अपि च अजः अग्निशून्यः इति वाक्यं प्रकृतौ वर्तते। पशुयागस्य प्रकृतिः अग्निशून्यः। तत्र पुंस्त्वम् एव विहितं वर्तते। इदं वाक्यं शाखान्तरीयवाक्यं तथापि अस्मात् वाक्यात् पुंस्त्वं ज्ञायते। एवञ्च विहितं यत् पुंस्त्वं तत् प्राकरणिकं वर्तते। प्राकरणिकेन पुंस्त्वेन अवरोधात् अनारभ्याधीतं स्त्रीत्वं न निविशते। अयमाशयः चित्रया युजेत पशुकामः इति वाक्यम् अनारभ्याधीतवाक्यम्। तत्र चित्रत्व स्त्रीत्व विशिष्ट करणत्वं विधीयते इति भवता उच्यते वाक्यभेदपरिहाराय। पशुनिष्ठं करणत्वं पूर्वमेव प्राप्तम् इति उक्तम्। तत्र सः मन्यते करणत्वम् इदं भिन्नमेव इति। करणत्वं भिन्नम् अतः विशिष्टं करणत्वम् एकम् अपूर्वं विधातुं शक्यते इति। तथापि प्राकरणिकेन पुंस्त्वेन अवरोधात् स्त्रीत्वं तत्र न निविशते इति वदति। तर्हि प्रकृतानामेव यागानां विचित्रद्रव्यकत्वेन लक्षणया चित्रापदं नामधेयम् इति। अस्माभिः चित्रा शब्दे रूढिः नाङ्गीक्रियते। चित्रद्रव्यकत्वसम्बन्धेन वैदिक प्रचुरप्रयोगात् निरूढलक्षणा स्वीक्रियते। चित्रा शब्दः निरूढलक्षणाय प्रकृतानां यागानां नामधेयम्। अत्र चित्रद्रव्यकत्वं नाम न बहुद्रव्यकत्वं द्विद्रव्यकत्वं। तैत्तिरीयशाखायां चित्रया युजेत पशुकामः इयं वै चित्रा इति आरभ्य पुरोडाश चरुद्रव्यकाणाम् आग्नेय त्वाष्ट्रादिसुप्तयागानां चरुपुरोडाश द्रव्यकत्वमेव अस्ति। द्विद्रव्यकत्वमेव वर्तते। अत्र एकयागत्वं वक्तुं न शक्यते। सम्प्रतिपन्नदेवताकत्वं नास्ति। सम्प्रतिपन्नदेवताकत्वं नाम बहूनां द्रव्याणां भिन्नदेवताकत्वं। बहूनां यागानां एकदेवताकत्वं। तदानीमपि यागभेदः अस्त्येव द्रव्यभेदात्। प्रकृते देवताभेदोऽपि वर्तते इति वदन्ति। तर्हि
स्त्री प्रत्ययः कथं संगच्छते चित्रा इति चित्रेण इति किल भवितव्यम् इति प्रश्नः तत्रोच्यते इष्ट्यभिप्रायेण स्त्रीलिङ्गम् चित्रा इष्टिः इति वक्तव्ये तत्र टाप् प्रत्ययः भवति किल अतः इष्ट्यभिप्रायेण स्त्री प्रत्ययः भवति यथा गीता इति शब्दः गीतासु उपनिषत्सु इति लिखन्ति उपनिषत् शब्दः विशेष्यवाचकशब्दः तत्सामूहिकव्याहारात् गीता इति स्त्रीलिङ्गप्रयोगः भगवता गीतम् इति किल वक्तव्यम् अन्यथा एवमेव पञ्चदशानि आज्यानि इत्यत्र पञ्चदशत्व विशिष्ट आज्यं विधातुं न शक्यते यतः असमस्तस्थले विशिष्टविधानं न संभवति प्राप्तस्तोत्रम् अनूद्य घृतस्य पञ्चदशत्वसङ्ख्यायाश्च विचारे वाक्यभेदः भवति अत्र पार्थसारथिमिश्रैः पञ्चदशानि आज्यानि इत्यत्र पञ्चदशत्व विशिष्ट आज्यस्तोत्राणां विधिः इत्युक्तम् खण्डदेवाचार्यैस्तु व्यस्तस्थले पदद्वयेन विशिष्टविधानं न सम्भवति इत्युच्यते एवञ्च पञ्चदशानि आज्यानि इत्यत्र प्राप्त आज्यस्तोत्रम् उद्दिश्य पञ्चदशत्व संख्यामात्रं विधीयते तत्र शङ्का आज्यैस्तुवते इति स्तोत्र उत्पत्तिवाक्ये आज्यविशिष्ट स्तोत्रविधानं स्वीक्रियताम् आज्यशब्दस्य गतम् अर्थः इति प्रकृते घृतमुद्दिश्य संख्यामात्रविधानम् इति शङ्का तत्र वदति घृतादीनां स्तोत्रे करणत्वं न सम्भवति अतः आज्ये स्तुवते इत्यत्र विशिष्टविधानं न सम्भवति इति स्तोत्रं नाम गुणनिष्ठगुणाविधानं तत् शब्दैकसाध्यम् तत्र आज्यस्य कथं करणत्वम् सोमेन यजेत इत्यत्र सोमपदस्य मत्वर्थलक्षणा कृता सोमवत्वं यागे सम्भवति यागस्य द्रव्यकरणकत्वात् स्तोत्रस्य तु द्रव्यकरणकत्वं नास्ति आज्यानामपि सन्निधिस्थापनमात्रेण स्मारकत्वात् करणत्वं भवतु आज्यानि स्थाप्यन्ते चेत् स्तोत्राणां स्मारणं भवति यथा रथघोषेण
माहेन्द्रस्य स्तोत्रम् उपाकरोति इत्यत्र आज्ञादानाख्य उपाकरणे रथघोषस्य करणत्वं स्वीक्रियते तद्वत् इति शंका। रथघोषस्य नेत्रकरादि व्यापारवत् आज्ञादानाख्य उपाकरणे करणत्वं संभवति, परन्तु आज्यस्य तादृश करणत्वं वक्तुं न शक्यते। एवञ्च पंचदशानि आज्यानि इत्यत्र पंचदश शब्दः स्तोत्र साधने वर्तमान संख्यापरः। स्तोमे डविधि पंचदशाद्यर्थे इति सूत्रम्। स्तोमो नाम स्तोत्रमानम्। स्तोत्रस्य मानं तावत् ऋद्वारा भवति। ऋचा पंचदशत्व संख्या भवति चेत् स्तोत्रस्य पंचदशत्व संख्या इति यावत्। तथा च आज्यैस्तुवते पृष्ठैस्तुवते इत्यत्र तथैव पंचदशानि आज्यानि सप्तदशानि पृष्ठानि इत्यत्र च आज्यपदं पृष्ठपदं च स्तोत्रनामधेयं। स्तोत्रीया या ऋक् तद्गत संख्या स्तोमः भवति। यदि आज्य शब्दः घृतपरः तर्हि पंचदशानि इत्यत्र डप् प्रत्यय विधानं स्तोमे क्रियमाणम् अनुपपन्नं स्यात्। स्तोमे डविधि पंचदशाद्यर्थे इति सूत्रम् घृतगत संख्या विधीयते चेत् पंचदशानि इत्यत्र डप् प्रत्ययः अनुपन्नः स्यात्। तथा च आज्यमनोज्य पंचदशत्व संख्या विधीयते। पृष्ठम अनोज्य सप्तदशत्व संख्या विधीयते इति स्थितिः। आज्यैस्तुवते इति आज्योत्पत्तिवाक्ये तत्संज्ञकानि चत्वारि स्तोत्राणि विधीयन्ते। आज्यैः इति बहुवचनमस्ति। बहुवचनबलात् बहुत्वं ज्ञायते। तत्र गमकबलात् चत्वारि आज्यस्तोत्राणि इति लभ्यते। कपिञ्जलान् आलभेत इति वाक्यम्। तत्र बहुवचनप्रयोगात् तृत्वेनैव बहुत्वम् उपपद्यते इति कृत्वा बहुत्वं तृत्वरूपं स्वीक्रियते इति सिद्धान्तः कृतः। प्रकृते तावत् बहुत्वबलात् तृत्वं न्यूनातिन्यूनं लब्धम्।
परन्तु प्रकृते चत्वारि स्तोत्राणि आद्यसंज्ञकानि स्वीक्रियन्ते। किं तत्र गमकम् इति चेत् अग्न आयाहि वीतये आनो मित्रावरुणा आयाहि सुषमाहितम् इन्द्राग्नि आगतगं सुतम् इति उत्तराग्रन्थे बहिष्पवमान सामत्रयाद् ऊर्ध्वम् गायत्र साम्न गीयमानानि चत्वारि त्रिचानि आम्नातानि एवञ्च चतुर्णाम् त्रिचान् आम्नानम् इति गमकमस्ति इति कृत्वा त्रित्व अधिक चतुष्टयसङ्ख्या परम् बहुवचनम् इति लभ्यते। एवम् पृष्ठोत्पत्तिवाक्ये अपि षट् पृष्ठानि भवन्ति इति वाक्यान्तरम् वर्तते। पृष्ठोत्पत्तिवाक्यम् पृष्ठैः स्तुवते इति वाक्यम्। तत्र षट् पृष्ठानि ग्राह्यानि भवन्ति। तत्रापि गमक सांकृत बहुवचनमेव प्रमाणं भवति। तत्र षट्पृष्ठानि रथान्तरं बृहत् वैरूपं वैराजं शाक्वरं रैवतम् इति उच्यते। तत्र तावत् पृष्ठशब्दः साम्नां नाम पृष्ठस्तोत्रं नाम किम् इति चेत् अभित्वा शूरनो नमो दिवः त्वामिद्धि हवामहे कयानश्चित्राभवत् तम्बोधस्ममृतीशम् अभिप्रवस्फुराधसम् तरोभिर्वो विदद्वसुः इति षण्णाम् त्रिचान् उत्तराग्रन्थे आम्नानात् तेषु रथंतर बृहद वामदेव्य नवदश शैत कालेयानि षट् सामानि उक्तानि इति कृत्वा तेषु स्तोत्रेषु पृष्ठशब्दप्रयोगः। एतावदेव अस्माभिः इदानीं ज्ञातव्यम्। तत्र वक्तव्यम् अनन्तरं वदामि। तथा च षट् त्रिचानि उत्तराग्रन्थे पठितानि तत्र क्रमेण रथान्तरादि सामानि आख्यातानि भवन्ति। एवञ्च एतेषां क्रमेण रथान्तरादि साम्ना सत्वा षट् त्रिचानि षट् सामानि इति कृत्वा षट् पृष्ठानि भवन्ति। षण्णां पृष्ठानां सत्त्वे सप्तदशत्वसङ्ख्याविधानम् अभ्यासेन सम्पद्यते। पंचभ्यः हिं करोति स तिसृभिः स एकया पंचभ्यः हिं करोति सः एकया स तिसृभिः
स एकया सप्तभ्यो हिंकरोति स एकया सतसुभिः इति विष्णुतिः उक्ता वर्तते। अत्र पश्यन्तु पंचभ्यः इति द्विवारम् उक्तम्, सप्तभ्यः इति एकवारम् उक्तम्। आहत्य सप्तदशत्वसङ्ख्या सम्पन्ना। हिंकरोति इत्यस्य हिम् इति कथनम्। सः तिसृभिः स एकया इत्यस्ति। तत्र पंचत्व संख्या उच्यते। पुनः तिसृभिः स एकया इति उच्यते। प्रथमतः तिसृभिः एकया इत्युक्तम्, अनन्तरम् एकया तिसृभिः एकया इत्युक्तम्, पुनः सप्तभ्यः हिंकरोति इति स्थले स एकया स तिसृभिः इत्युक्तम्। अयम् आशयः विष्णुतिः नाम शलाका विशेषाः। ताः शलाकाः औदुम्बर्यः भवन्ति, उदुम्बर शलाकाः भवन्ति। ताभिः गणना क्रियते। स्तोत्रीयाः ऋचः तासाम् सामगानं भवति, तदानीं स्तोत्रनिष्पत्तिः भवति। तदानीं कति स्तोत्राणि सम्पन्नानि इति ज्ञातुं तत्र विभिन्न आकारेण नाम विभिन्न दिशि शलाकाः स्थाप्यन्ते। ताः स्थाप्यन्ते चेत् संख्याज्ञानं भवति। अत्र तिसृभिः एकया इत्यादि कथनेन अभ्यासः ज्ञायते इति अभिप्रायः। तत्र बृहत्पक्षे शैतम्, रथन्तरपक्षे नौधसम् इति व्यवस्थितविकल्पः भवति। एवञ्च चत्वारेव स्तोत्राणि नियतानि भवन्ति इति आशयः। अत्र कर्तव्याः विचाराः कौस्तुभे कृताः इति वदन्ति खण्डदेवाचार्याः। तत्र पृष्ठं बहु भवति वा, पृष्ठम् एकमेव भवति वा इति विचारः कृतः। तत्र पृष्ठद्वित्वम् इति पार्थसारथिमिश्रः वदति, एकमेव पृष्ठम् इति अन्ये आचार्याः वदन्ति। पृष्ठशब्दः बहुवचनान्तप्रयुक्तः। पुरोडाशान् अलङ्कुरु इत्यत्र पुरोडाशान् इति बहुवचनं यथा वा गौणं तद्वत् पृष्ठैः स्तुवते इत्यादौ बहुवचनं गौणम् इति वदन्ति। विधिरसायने पृष्ठद्वये शक्तिः इत्युक्तम्। परन्तु खण्डदेवाचार्यः षट् स्तोत्राणि पृष्ठैः स्तुवते इत्यत्र विधीयन्ते। पृष्ठद्वयं नास्ति, पृष्ठद्वयमेव इत्यपि नास्ति।
एकमेव पृष्ठम् इति न्यायसुधाकारेण उक्तमपि न समीचीनम् इति विस्तरेण प्रतिपादितवन्तः कौस्तुभे।